दुर्योधनं युवराज इति घोषयितुं राज्याभिषेकस्य सज्जता कुर्मः। एवं वरया राज्याभिषेकस्य आवश्यकता नास्ति महाराज। बालकानां शिक्षणम् एव सम्पूर्णं न अभवत्। प्रथमं योग्यं गुरुं नियुज्य तेषां शिक्षणं सम्पन्नं कुर्मः। तदनन्तरं योग्यं राजकुमारं युवराजः इति घोषयामः। अस्तु ताता, तथैव भवतु। विदुर, सिद्धतां कुरु। अस्तु महाराज, एकं योग्यं गुरुम् अन्विष्य बालान् तस्य गुरुकुलं प्रेषयितुं सिद्धतां करोमि। युधिष्ठिर, दुर्योधन गुरुकुलं प्रति प्रस्थानार्थं महाराजात् अनुमतिं स्वीकुरुताम्। गच्छन्तु पुत्राः, उत्तमरीत्या प्रशिक्षणं स्वीकृत्य प्रत्यागच्छन्तु। पुत्राः, भवतां कृते मम आशीर्वादः सर्वदा भवति। गुरुकुले भवन्तः सर्वे सर्वदा ऐक्यभावेन भवन्तु। भवन्तः भ्रातृभिः सह प्रीत्या व्यवहारं कुर्वन्तु। हे भीम, भवान् भवन्तः अनुजान् जागरूकतया रक्षतु। सर्वे उत्तमं शिक्षणं स्वीकृत्य प्रत्यागच्छन्तु। तथैव भवतु माता। अहं मम अनुजान् बहु जागरूकतया पालयामि। किन्तु एतं सहदेवं मम हस्तात् कः रक्षति? माता, भवती अस्माकं चिन्ता मा कुरु। वयं सर्वे उत्तमयोधाः भूत्वा भवत्याः पुरतः आगमिष्यामः इति मम प्रतिज्ञा। भवतां सर्वेषां विषये मम विश्वासः अस्ति अर्जुन। सर्वेषां बालकानां स्वागतम्। अद्यारभ्य भवतं कृते एकोऽपि राजवैभोगः न भविष्यति। सर्वे समानाः भूत्वा प्रशिक्षणं प्राप्नुवन्तु। श्वः प्रातः सूर्योदयसमये प्रशिक्षणम् आरप्स्यते। अद्य वयं धनुर्विद्यायाः प्रशिक्षणस्य प्रारम्भं कुर्मः। तस्यां दूरवृक्षशाखायां तां पक्षिपुत्थलीं पश्यन्तु। भवद्भिः सर्वैः तस्याः पुत्थल्याः नेत्रे लक्ष्यं साधनीयम्। युधिष्ठिर, भवान् अग्रजः अस्ति। प्रथमं भवान् प्रयत्नं करोतु। किं पश्यति? मह्यं पक्षिपुत्तली दृश्यते। तस्याः वामतः पक्षिणां नीडः अस्ति। बाणप्रयोगसमये मया अवधानं दातव्यम्। यदि मम बाणः नीडः स्पृशति तदा नीडः अधः पतति। अधः पिपीलिकायाः समूहः भग्नः भवति। भवान् उत्तमरूपेण अवलोकनं कृतवान् अस्ति। किन्तु एतत् सूक्ष्म अवलोकनं धनुर्विद्या कृते योग्यः न। भीम, भवान् आगच्छतु। लक्ष्यं साधयतु। किं पश्यति? आचार्य, अग्रजः यद् उक्तवान् तत् सर्वं मह्यमपि दृश्यते। किन्तु तेन सह वृक्षे स्थितानि मधुराणि फलानि अपि दृश्यते। भीम, भवान् तु धनुर्धारिः भवितुं न योग्यः। गच्छतु। दुर्योधन, भवान् आगत्य प्रयत्नं कुरु। आचार्य, मया कस्य उपरि प्रहारः करणीयः? पक्षिणं पातयामि वा पूर्णशाखां वा? पक्षिणः नेत्रं भेतव्यं दुर्योधन। किन्तु पक्षी अधः न पतेत्। तत् कथम् आचार्य? बाणप्रहारस्य
परिणामः भवति एव खलु। पक्षिः पतति एव। परिणामस्य उपरि नियन्त्रणं नास्ति चेत् बाणप्रहारः न करणीयः। गच्छतु। अत्र विद्यमानेषु राजकुमारेषु कोऽपि एतां विद्यां न जानाति वा? मम पित्रा मम कृते दत्तः प्रथमः पाठः एषः। अर्जुन, लक्ष्यं साधयतु। किं पश्यति भवान्? आचार्य, मह्यं तु केवलं पक्षिपुत्तल्याः नेत्रमेव दृश्यते। बाणप्रयोगं कुरु। अत्युत्तमम् अर्जुन। अहं भवन्तं विश्वस्य सर्वश्रेष्ठ धनुर्धारिणं करोमि। एषा मम प्रतिज्ञा अस्ति। अद्य श्रवणशक्तिम् उपयुज्य लक्ष्यं भेदनीयम्। अतः एव रात्रिसमये अभ्यासः। अर्जुन, शृणोतु। शब्दः कुतः आगच्छन्नस्ति इति श्रुत्वा बाणप्रयोगं करोतु। एषः कस्य बाणः? अत्र कथम् आगतः? समीपे कोऽपि न दृश्यते। कोऽपि अस्ति वा तत्र? भवान् कः? मम मूर्तिं निर्माय अत्र किं कुर्वन् अस्ति? आचार्य, मम नाम एकलव्यः। अहं भवतः शिक्षणं दृष्ट्वा एव धनुर्विद्यां प्राप्तवान् अस्मि। अहं भवतः पुरतः मम विद्यां प्रदर्शयितुम् इच्छामि। किं त्वं मत्तः शिक्षणं प्राप्तवान् वा? कथं शक्यते? अहं भवन्तं न शिक्षितवान् एव। सत्यमाचार्य, अहं भवतः शिक्षणं दूरतः दृष्ट्वा अत्र आगत्य अभ्यासं कृतवान्। अस्तु, दर्शयतु। पश्यामः किं ज्ञानं प्राप्तवान् इति। भेष, किन्तु भवान् जानाति खलु, गुरुदक्षिणां दत्त्वा एव विद्यायाः प्रयोगः करणीयः इति। गुरुदक्षिणां दत्त्वा एव ज्ञानस्य उपयोगं कर्तुं शक्नोति भवान्। तथैव भवतु आचार्य। इदानीमेव अहं भवतः कृते गुरुदक्षिणां ददामि। एतत् मम भाग्यं। पृच्छतु गुरुदेव, किम् इच्छति? एकलव्य, भवान् मम कृते दक्षिणहस्तस्य अङ्गुष्ठं गुरुदक्षिणारूपेण ददातु। सर्वे दृष्टवन्तः किल एकलव्यस्य गुरोः प्रतिभक्तिः कथम् अस्ति इति। यदा आचार्यः अङ्गुष्ठं पृष्टवान्, एकलव्यः एकं क्षणमपि न चिन्तितवान्। यदा मम अङ्गुष्ठः नास्ति चेत् इतः परं बाणं प्रयोगः न शक्यते इति। तत्क्षणमेव तस्य अङ्गुष्ठं गुरवे समर्पितवान्, महतीं गुरुभक्तिं प्रदर्शितवान्। नाटके भागं गृहीतवन्तः बालाः सात्विक, गुरुप्रणीता, शाश्वत, आत्माराम, मन्बित, हर्षितः, प्रथमः, अमोघः, आदित्रा, सचितः, मैत्री च। पूरवः, कीर्तिराजः च। अस्य नाटकस्य निर्देशनं कृतवत्यः चैत्रा भगिनी, नेत्रा भगिनी च। धन्यवादः।